श्री बाला खड्गमाला बालाखड्गमालास्तोत्रम् ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौं नमः बाला बालात्रिपुरसुन्दर्यै हृदयदेवी शिरोदेवी शिखादेवी कवचदेवी नेत्रदेवी अस्त्रदेवी दिव्योगाख्यगुरुरूपिणी प्रकाशानन्दमयी परमेशानन्दमयी परशिवानन्दमयी कामेश्वरानन्दमयी मोक्षानन्दमयी कामानन्दमयि अमृतानन्दमयि सिद्धौघाख्यगुरुरूपिणि ईशानमयि तत्पुरुषमयि अघोरमयि वामदेवमयि सद्योजातमयि मानौघाख्यगुरुरूपिणि गगनानन्दमयि विश्वानन्दमयि विमलानन्दमयि मदनानन्दमयि आत्मानन्दमयि प्रियानन्दमयि गुरुचतुष्टयरूपिणि गुरुमयि परमगुरुमयि परात्परगुरुमयि परमेष्टिगुरुमयि सर्वज्ञे नित्यतृप्ते अनादिबोधे स्वतन्त्रे नित्यमलुप्ते रतिमयि प्रीतिमयि मनोभवामयि सर्वसंक्षोभणबाणमयि सर्वविद्रावणबाणमयि सर्वाकर्षणबाणमयि वशीकरणबाणमयि उन्मादनबाणमयि काममयि मन्मथमयि कन्दर्पमयि मकरध्वजमयि मनोभवमयि सुभगामयि भगामयि भगसर्पिणीमयि भगमालामयि अनङ्गामयि अनङ्गकुसुमामयि अनङ्गमेखलामयि अनङ्गमदनामयि ब्राह्मीमयि माहेश्वरीमये कौमारीमये वैष्णवीमये वाराहीमये इन्द्राणीमयि चामुण्डामये महालक्ष्मीमये असिताङ्गमयि रुरुमये चण्डमये क्रोधमये उन्मत्तमये कपालमये भीषणमये संहारमये कामरूपपीठमयि मलयपीठमयि कुलनागगरि गिरिपीठमयि कुलान्तकपीठमयि चौहारपीठमयि जालन्धरपीठमयि उड्यानपीठमयि देवीकोटपीठमयि हेतुकमयि त्रिपुरान्तकमयि वेतालमयि अग्निजिह्मयि कालान्तकमयि कपालमयि एकपादमयि भीमरूपमयि मलयमयि हाटकेश्वरमयि इन्द्रमयि अग्निमयि यममयि निवृतमयि वरुणमयि वायुमयि कुबेरमयि ईशानमयि ब्रह्ममयि अनन्तमयि वज्रमयि शक्तिमयि दण्डमयि खड्गमयि पाशमयि अङ्कुशमयि गदामयि त्रिशूलमयि पद्ममयी चक्रमयि श्री श्री श्रीश्री बालात्रिपुरसुन्दरी सर्वानंदमयी नमस्ते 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 स्वाहा सौं क्लीं ऐं इति स्तोत्रम्